ओम जातवेदसे सुनवामसोमरातीयतोर्दहातिवेदः सनः परुषति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं वारयानद्यो अस्मान् स्वस्तिभिर्दु दुर्गाणि विश्वा पूश्च पृथ्वी बहुलानवर्वे भवातो कायतनयाय संयोः विश्वार्णो दुर्गः जातवेदः सिन्धन्ननाव दुरितादिवर्षि अग्ने अत्रिवन्मनसा गुणानोऽस्माकं बोध्यपिता तनूनां पृतनाचतकं सहमानमग्रमध्यगं भुवेम परमात्सधस्तातु सनः परुषति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोष्कमेज्योध्वरेषु सनाच्च होता नव्यस्य सत्सि साञ्जाज्ञातरवं विप्रयस्वास्मभ्यं च सौभगमयजस्व गोभिर्जुष्टमयिजोनिषक्तं तवेन्द्र विष्णोर्णसञ्चरेम नाकस्य पृष्ठमविसंवसा नो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्यकुमार धीमहि तन्नो दुर्गिः प्रचोदयातु। श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिणि बालात्रिपुरसुन्दरी स्वरूप सर्वमङ्गलादेव्यै नमो नमः। प्रार्थना नमस्कारान् समर्पयामि।